श्रीगुरुभ्यो नमः। हरिः ओम। भो प्रियाः संस्कृतबान्धवाः संस्कृताध्ययनरताः, अद्य द्वितीयाविभक्तेः विषये किञ्चित् जानीमः। तदादौ पाठस्य आरम्भे प्रार्थनां कुर्मः। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। संस्कृतसम्भाषणावसरे वयं सुबन्तानां तिङन्तानाम् अव्ययानां च उपयोगं कुर्मः। वाक्येषु सुबन्तरूपाणि तिङन्तरूपाणि अव्ययानि च भवन्ति। सुबन्तरूपाणां ज्ञानम् अत्यन्तम् आवश्यकं संस्कृतेन सम्भाषणं कर्तुं। गतावधौ वयं प्रथमाविभक्तेः रूपाणि, प्रथमाविभक्त्यन्तानां शब्दानाम् उपयोगः कुत्र कुत्र भवति वाक्येषु तादृशविचारे ज्ञातवन्तः। अद्य वयं द्वितीयाविभक्तेः अभ्यासं करवाम। ततश्च द्वितीयाविभक्तिरूपाणि जानीमः। वाक्येषु कुत्र कुत्र द्वितीयाविभक्त्यन्तपदानि भवन्ति इत्यपि वयं पश्यामः। तदादौ द्वितीयाविभक्तेः शब्दरूपाणि एवं भवन्ति। अजन्तपुल्लिङ्गशब्दाः: गजं गजौ गजान्, कपिं कपि कपीन्, पशुं पशु पशून्, पितरं पितरौ पितॄन्, कर्तारं कर्तारौ कर्तॄन्, रायं रायौ रायः, सखायं सखायौ सखीन्, गां गावौ गाः। अजन्तस्त्रीलिङ्गशब्दाः एवं भवन्ति द्वितीयाविभक्तौ। बालिकां बालिके बालिकाः, श्रुतिं श्रुति श्रुतीः, नदीं नद्यौ नदीः, लक्ष्मीं लक्ष्म्यौ लक्ष्मीः, धेनुं धेनु धेनूः, वधूं वध्वौ वधूः, मातरं मातरौ मातॄः, स्वसारं स्वसारौ स्वसॄः। अधुना अजन्तनपुंसकलिङ्गशब्दाः कथं भवन्ति इति पश्यन्तु। अत्र गृहं गृहे गृहाणि, वारि वारिणि वारीणि, अस्ति अस्थिनि अस्थीनि, मधु मधुनि मधूनि, धातृ धातॄणि धातॄणि, वस्तु वस्तुनि वस्तूनि। इदानीं पुल्लिङ्गसर्वनामशब्दाः कथं भवन्ति इति तेषां रूपाणि पश्यामः। तं तौ तान्, एतं एतौ एतान्, अमुम् अमू अमून्, इमम् इमौ इमान्, कं कौ कान्, सर्वं सर्वौ सर्वान्, त्वां त्वा युवां वां युष्मान् वः, मां मा आवां नौ अस्मान् नः। अस्मद् युष्मत् शब्दौ त्रिषु लिङ्गेषु अपि भवतः। इदानीं स्त्रीलिङ्गसर्वनामशब्दान् पश्यामः। द्वितीयाविभक्तौ तेषां रूपाणि कथं भवन्ति इति। तां ते ताः, एताम् एते एताः, अमुम् अमू अमूः, इमाम् इमे इमाः, कां के काः, सर्वां सर्वे सर्वाः, त्वां त्वा युवां वां युष्मान् वः, मां मा आवां नौ अस्मान् नः। अधुना नपुंसकलिङ्गसर्वनामशब्दान् पश्यन्तु। तत्ते तानि, एतत् एते एतानि, अदः अमू अमूनि, इदम् इमे इमानि, किं के कानि, सर्वं सर्वे सर्वाणि, त्वां त्वा युवां वां युष्मान् वः, मां मा आवां नौ अस्मान् नः। अधुना हलङ्कलिङ्गशब्दाः द्वितीयाविभक्तौ कथं भवन्ति इति पश्यन्तु। अत्र भवन्तं भवन्तौ भवतः, राजानं राजानौ राज्ञः, प्राणिनं प्राणिनौ प्राणिनः,
युवानं युवानौ यूनः महान्तं महान्तौ महतः तादृशं तादृशौ तादृशः विद्वांसं विद्वांसौ विदुषः वेधसं वेधसौ वेधसः। सम्प्रति हलन्त स्त्रीलिंग शब्द रूपाणि अत्र पश्यन्तु। द्वितीया विभक्तौ दिवं दिवौ दिवः, गिरं गिरौ गिरः, वाचं वाचौ वाचः, प्रावृषं प्रावृषौ प्रावृषः, सरिदं सरिदौ सरिदः, आशिषम् आशिषौ आशिषः, आपदम् आपदौ आपदः, सीमानं सीमानौ सीम्नः। सम्प्रति हलन्त नपुंसकलिंग शब्द रूपाणि पश्यामः। द्वितीया विभक्तौ ब्रह्म ब्रह्मणि ब्रह्माणि, अहः अहनि अहानि, जगत् जगति जगन्ति, मनः मनसि मनांसि, हविः हविषि हवींषि, धनुः धनुषि धनूंषि। इदानीं द्वितीया विभक्ति रूपाणां वाक्याभ्यासं करवाम। तदादौ सामान्यवाक्येषु अर्थात् कर्तरिप्रयोगे अथवा कर्तृवाच्यविशिष्टवाक्येषु कर्मकारकद्योतकपदं द्वितीया विभक्त्यन्तं भवेत् इति अस्माभिः स्मर्तव्यं। कर्मकारकद्योतकं पदं द्वितीया विभक्त्यन्तं भवेत्। उदाहरणं पश्यन्तु। जनकः ग्रामं गच्छति। अत्र कर्तृपदमस्ति जनकः, ग्रामं कर्मपदम्, अतः कर्मकारकद्योतकं पदम् अस्ति ग्रामशब्दः, तस्य द्वितीया विभक्तिरूपं ग्रामं। जनकः ग्रामं गच्छति। रामः सीताम् अपश्यत्। रामः अपश्यत्, काम् अपश्यत्? सीताम् अपश्यत्। शिक्षकः छात्रौ पृच्छति। छात्रं छात्रौ छात्रान्। द्वितीया विभक्तौ द्विवचने छात्रौ इति रूपं। शिक्षकः छात्रद्वयं पृच्छति इत्यस्मिन् अर्थे छात्रौ पृच्छति। कपयः फलानि खादन्तु। फलं फले फलानि, फलं फले फलानि। द्वितीया विभक्त्यन्तं बहुवचने फलानि इति रूपम् अस्ति। कपयः फलानि खादन्तु। शिष्यः गुरून् नमति। गुरुं गुरु गुरून्, गुरून् नमति। अहं पितरौ सेविष्ये। पितरं पितरौ पितॄन्। अहं मातापितरौ सेविष्ये इत्यस्मिन् अर्थे। अग्रे इतोपि कानिचन उदाहरणानि स्वीकुर्मः। भक्ताः नदीः पश्यन्ति। नदीं नद्यौ नदीः, अनेकाः नदीः पश्यन्ति भक्ताः इत्यस्मिन् अर्थे। सेवकाः राजानं सेवन्ते। राजानं राजानौ राज्ञः। सेवकाः राजानं सेवन्ते। नृपः विदुषः पृच्छति। विद्वान् विद्वांसौ विद्वांसः, विद्वांसं विद्वांसौ विदुषः इति द्वितीया विभक्तौ बहुवचने एतद्रूपं भवति। नृपः विदुषः पृच्छति। सिंहः करिणं हन्ति। करी करिणौ करिणः इत्यस्य द्वितीया विभक्तौ एकवचने सिंहः करिणं गजं हन्ति। अहं भवन्तौ अनुसरामि। भवान् भवन्तौ भवन्तः, भवन्तं भवन्तौ भवतः। अत्र प्रथमा विभक्तौ द्विवचनेपि भवन्तौ इति रूपं भवति। द्वितीया विभक्तौ द्विवचनेपि भवन्तौ इति रूपमेव भवति। किन्तु अत्र अहम् इति कर्तृपदम् अस्ति, भवन्तौ इति कर्मपदम्, अतः भवन्तौ इति द्वितीया विभक्तिः अस्ति। द्वितीया विभक्तौ द्विवचने। श्रीरामः धनुः उन्नयति। अत्र वाक्ये धनुः इति पदं द्वितीया विभक्तौ एकवचने प्रयुक्तं। श्रीरामः धनुः उन्नयति इति। पुनः कानिचन उदाहरणानि दर्शयामि। त्वं तां पश्य। अत्र ताम् इति सर्वनामपदं स्त्रीलिङ्गे द्वितीया विभक्तौ उपयुक्तं। त्वं तां पश्य, तां बालिकां पश्य इत्यस्मिन् अर्थे।
वयं कान् वदाम, अत्र कान् बालकान् वदाम इत्यस्मिन् अर्थे कं कौ कान् इति पुंलिङ्गद्वितीयाविभक्तिबहुवचनरूपम्। अग्रे समर्थाः सर्वाणि कुर्युः, सर्वनामशब्दस्य द्वितीयाविभक्तिबहुवचनरूपं सर्वाणि इति। नपुंसकलिङ्गे समर्थाः सर्वाणि कर्माणि कुर्युः इत्यस्मिन् अर्थे शिक्षकः अमुम् अपश्यत्, अमुं बालम् अपश्यत्, शिक्षकः अमुं बालम् अपश्यत्। अत्र अमुम् इति द्वितीयाविभक्त्यन्तं रूपं। देवः अस्मान् रक्षतु, देवः भगवान् अस्मान् नः रक्षतु, देवः इति कर्तृपदम्, अस्मान् रक्षतु इति। माता युवां पृच्छति, माता युवां, त्वां त्वा युवां वां युष्मान् वः, युवाम् इति द्वितीयाविभक्तौ द्विवचनरूपं भवति। माता युवां पृच्छति। अग्रे पश्यन्तु, सकर्मकात् त्वा ल्यप् तुमुन्नान्तात् पदात् पूर्वं द्वितीयाविभक्तिः भवेत् इति द्वितीयः कश्चन नियमः। द्वितीयाविभक्तिरूपम् अत्र वयं स्वीकुर्मः। उदाहरणानि पश्यामः। विद्यार्थी पाठं पठित्वा लिखति, अत्र पठित्वा इति क्त्वान्तं रूपमस्ति, तस्मात् पूर्वं पाठशब्दस्य द्वितीयाविभक्तिरूपम् अत्र दत्तम्। अर्थात् क्त्वान्तात् पूर्वं वयं द्वितीयाविभक्तिरूपाणाम् उपयोगं कुर्मः। अत्र पठित्वा इति सकर्मकधातुविशिष्टः शब्दः अस्ति, अतः द्वितीयाविभक्तिरूपं वयम् उपयुज्य वाक्यानि करवाम। भक्ताः नदीः गत्वा स्नान्ति, अत्र कर्तृपदमस्ति भक्ताः नदीः गत्वा स्नान्ति। पश्यन्तु, अत्र नदीः इति द्वितीयाविभक्तौ बहुवचनरूपम् अत्र दत्तं। भक्ताः नदीं गत्वा, किमर्थम् इत्युक्ते अत्र त्वान्तपदात् पूर्वं नदीशब्दस्य उपयोगः कृतः, तस्य द्वितीयाविभक्तिरूपमेव प्रयोक्तव्यम्। कविः काव्यानि रचयित्वा तुष्यति, कविः तुष्यति, कथं काव्यानि रचयित्वा तुष्यति। अत्र रचयित्वा इति त्वान्तं पदमस्ति, तस्मात् पूर्वं द्वितीयाविभक्तेः प्रयोगः कर्तव्यः, काव्यानि इति। गुरुः माम् उक्त्वा गच्छति, गुरुः गच्छति माम् उक्त्वा, अत्र उक्त्वा इति सकर्मकधातोः क्त्वा प्रत्ययान्तं रूपं दत्तम्, अतः तस्मात् पूर्वम् अस्मत् शब्दस्य द्वितीयाविभक्तिरूपं माम् इति प्रयोक्तव्यम्। गुरुः माम् उक्त्वा गच्छति। अग्रे पश्यामः कानिचन उदाहरणानि। शिशुः क्षीरं निपीय क्रीडति, अत्र लेबन्तं रूपमस्ति निपीय इति, तस्मात् पूर्वं यत् पदम् उपयुक्तं क्षीरम् इति द्वितीयाविभक्तिरूपम्। सेवकाः वस्तूनि आनीय स्थापयन्ति, अत्रापि आनीय इति लेबन्तं रूपं, तस्मात् पूर्वं वस्तूनि, वस्तुनि वस्तूनि इति द्वितीयाविभक्तेः बहुवचनरूपम्। अग्रिमं वाक्यं पश्यत। शिष्यः गुरोः चरणौ संस्पृश्य नमति, शिष्यः अत्र नमति, सः गुरोः चरणौ संस्पृश्य। किमर्थं चरणौ इति उपयुक्तं? यतः संस्पृश्य इति लेबन्तपदात् पूर्वं यत् पदं भवति तत्तु द्वितीयाविभक्तौ भवेत् इति अस्माकं नियमः। अग्रिमं वाक्यम् अत्र अस्ति। मन्त्री राजानं निवेद्य उपविशति, मन्त्री राजानं निवेद्य, निवेद्य इत्यस्मात् लेबन्तात् पूर्वं राजानम् इति पदं द्वितीयाविभक्तौ प्रयोक्तव्यम्। अग्रे कानिचन वाक्यानि वयं पश्यामः। पुत्रः मातरं द्रष्टुम् आगच्छति, अत्र द्रष्टुम् इति तुमुन्नान्तं पदमस्ति, तस्मात् पूर्वं मातृशब्दः अस्ति, अतः मातृशब्दस्य द्वितीयाविभक्तिरूपमस्ति मातरम्
इति तदर्थमेव पुत्रः मातरं द्रष्टुम् आगच्छति इति वयम् उपयोगं कुर्मः द्वितीयाविभक्तेः। छात्राः श्लोकान् गातुं वाञ्छन्ति। अत्र पश्यन्तु, गै धातोः तुमुन्नान्तं रूपमस्ति, तस्मात् श्लोकशब्दः अस्ति। श्लोकशब्दस्य द्वितीयाविभक्ति बहुवचनरूपं वयं स्वीकुर्मः, तदा छात्राः श्लोकान् गातुं वाञ्छन्ति, एवं द्वितीयाविभक्तिरूपम् अत्र उपयोगं कुर्मः। अग्रिमं वाक्यं, युवकः नदीं तर्तुम् इच्छति। युवकः इच्छति किं कर्तुं? नदीं तर्तुम् इच्छति। अत्र तर्तुम् इति तुमुन्नान्तं पदं, तस्मात् नदीम् इति द्वितीयाविभक्तिरूपस्य उपयोगं वयं कृतवन्तः। अग्रे पश्यत, वृद्धः भगवन्तं प्रणन्तुं मन्दिरं गच्छति। वृद्धः कुत्र गच्छति? मन्दिरं गच्छति। किमर्थं? भगवन्तं प्रणन्तुम्। अत्र भगवन्तम् इति द्वितीयाविभक्तेः प्रयोगः किमर्थम् इत्युक्ते, प्रणन्तुम् इत्यस्मात् तुमुन्नन्तात् पूर्वम् एतत् पदम् आगतमस्ति, अतः द्वितीयाविभक्तेः रूपं वयं तत्र उपयुज्य वाक्यं पूर्णं कुर्मः। अग्रे पश्यत, यत्र वाक्येषु एतादृशानि विशिष्टानि पदानि आगच्छन्ति तत्रापि वयं द्वितीयाविभक्तेः उपयोगं कुर्मः। अभितः, परितः, समय, निकष, हा, प्रति, धिक्, उभयतः, सर्वतः एतादृशानाम् अथवा इत्येषां पदानां योगे द्वितीयाविभक्तिः भवेत् इति नियमः स्मर्तव्यः। उदाहरणानि एवं सन्ति। प्रथमं, ग्रामम् अभितः वृक्षाः सन्ति। किमर्थं ग्रामम् इति द्वितीयाविभक्तेः उपयोगः अत्र कृतः इत्युक्ते, अभितः इति पदस्य सम्बन्धः अत्र अस्ति। तस्मात् हरिं परितः देवाः सन्ति। अत्रापि परितः इति विशिष्टं पदम् अस्ति, तस्य सम्बन्धः अत्र हरिशब्देन साकं वर्तते, अतः हरिशब्दः द्वितीयाविभक्तौ प्रयुक्तः। हरिं परितः इति। नदीं समया बाला अक्रीडन्। नदीं समया बालाः अक्रीडन् इत्यस्मिन् अर्थे समया इति पदस्य उपयोगात् अथवा सम्बन्धात् नदीशब्दस्य द्वितीयाविभक्तौ प्रयोगः उचितः अस्ति। पुष्पाणि निकषा फलानि आसन्। पुष्पाणि निकषा, अत्र पुष्पाणि इति द्वितीयाविभक्ति बहुवचनरूपं। निकषा इति विशिष्टपदस्य उपयोगात् वाक्ये वयं द्वितीयाविभक्तेः उपयोगं कुर्मः। हा देवदत्तं। हा देवदत्तम् इत्यत्र हा इति विशिष्टं शब्दं वयम् उपयुज्य वाक्यनिर्माणं कर्तुम् उद्यताः, अतः देवदत्तम् इति हा इति विशिष्टशब्दस्य योगत्वात् देवदत्तशब्दस्य द्वितीयाविभक्तेः रूपम् अत्र उपयुक्तम्। हा देवदत्तम् इति। अग्रिमं वाक्यं पश्यत, बुभुक्षितन्न प्रतिभाति किञ्चित्। अति प्रति इति विशिष्टशब्दस्य उपयोगः कृतः अस्ति, अतः तत्सम्बद्धं पदं बुभुक्षितपदं द्वितीयाविभक्तौ प्रयुक्तम्। धिक्तान् कौरवान्। धिक् इति विशिष्टस्य पदस्य प्रयोगः कृतः इति कारणात् तान् कौरवान् इति द्वितीयाविभक्तेः रूपाणि अत्र प्रयुक्तानि। गुरुम् उभयतः शिष्याः अतिष्ठन्। उभयतः इत्यस्य प्रयोगे तत्सम्बद्धं पदं द्वितीयाविभक्तौ भवेत् इति नियमः अत्र स्मृतः, तस्मात् गुरुम् इति द्वितीयाविभक्तिरूपम् अत्र उपयुक्तम्। अग्रे पश्यत, पृथक्, विना, नाना, अन्तरा, अन्तरेण इत्येषां पदानां योगे द्वितीयाविभक्तिः भवेत् इति कश्चन नियमः स्मर्तव्यः। तं नियमम् अनुसृत्य कानिचन वाक्यानि वयं रचयामः। ज्ञानं पृथक् मोक्षो नास्ति। अत्र पृथक् इति पदस्य उपयोगः कृतः, अतः ज्ञानम् इति द्वितीयाविभक्तौ एव उपयोक्तव्यम्। वायुं विना जीवनं न शक्यते।
सामान्यप्रयोगे सम्भाषणावसरे वयम् एतादृशवाक्यानि उपयुज्य अस्माकम् अभिप्रायं वदामः तदा स्मर्तव्यं विना इत्यस्य उपयोगे द्वितीयाविभक्तेः प्रयोगः तत्र भवेत्। वायुं विना जीवनं न शक्यते। लेखनीम् अन्तरेण शालां न गच्छ, अन्तरेण इत्यस्य उपयोगः कृतः, अतः लेखनीम् इति द्वितीयाविभक्तिरूपमेव उपयोक्तव्यम्। अग्रिमे वाक्ये त्वां माम् अन्तरा न भेदः, त्वां माम् अन्तरा न भेदः अर्थात् आवयोः मध्ये भेदः नास्ति इत्यस्मिन् अर्थे प्रयुक्तः इति भाति। अत्र त्वां माम् इति पदद्वयमपि द्वितीयाविभक्तौ प्रयुक्तम्। एवमेव कालस्य अध्वनस्य गुणेन क्रिया द्रव्येण वा निरन्तरसंयोगे द्वितीयाविभक्तिः भवेत्। अयं नियमः स्मर्तव्यः। उदाहरणेन स्पष्टं भवेत्। मासं मङ्गलोत्सवः कालसूचकपदमस्ति। मङ्गलोत्सवः मासं पूर्णं प्रचलति इत्यस्मिन् अर्थे मासं मङ्गलोत्सवः। सप्ताहम् अधीते, सप्ताहपूर्णं सः अध्ययनं करोति इत्यस्मिन् अर्थे सप्ताहम् अधीते। मासं गुडधानाः, मासं गुडधानाः अत्रापि द्वितीयाविभक्तेः प्रयोगः कृतः। योजनं कुटिला नदी, योजनं कुटिला नदी अत्रापि द्वितीयाविभक्तेः प्रयोगः करणीयः। योजनं पठति, तावत् दूरं पठति इत्यस्मिन् अर्थे योजनं पठति। योजनं पर्वतः, पर्वतः विस्तृतः वर्तते इत्यस्मिन् अर्थे योजनं पर्वतः द्वितीयाविभक्तेः उपयोगः कृतः। एवमेव अधि उपसर्गपूर्वकस्य शीं स्वप्ने, स्था गतिनिवृत्तौ, आस उपवेशने इत्येतेषां धातूनाम् आधारस्य द्वितीयाविभक्तिः भवेत् इति अन्यः कश्चन नियमः द्वितीयाविभक्तेः उपयोगार्थम्। हरिः वैकुण्ठम् अधिशेते इति उदाहरणं प्रसिद्धमस्ति। हरः कैलासम् अधितिष्ठति। अधि इत्यस्य उपसर्गस्य शीं धातोः पुनः स्था धातोः अत्र सम्बन्धः अस्ति इति कारणात् आधाररूपस्य वैकुण्ठस्य अथवा कैलासस्य द्वितीयाविभक्तिरूपम् अत्र उपयुक्तम् इति स्मर्तव्यम्। सत्यलोकम् अध्यास्ते प्रजापतिः, अत्रापि सत्यलोकम् इति द्वितीयाविभक्तिरूपं। पर्वतम् अध्यास्ते पार्वती, पर्वतम् इति द्वितीयाविभक्तेः रूपं। बालः सन्मार्गम् अभिनिवेशते, सन्मार्गम् इति द्वितीयाविभक्तेः रूपम्। अभिनिवेशते इत्यस्मात् कारणात्। बहवो नगरम् अधिवसन्ति, बहवः जनाः नगरम् अधिवसन्ति अत्रापि उपर्युक्तः नियमः सदा स्मर्तव्यः। एवमेव अनीप्सितमपि कर्मकारकत्वात् द्वितीयाविभक्तिः भवति इति अन्यः कश्चन नियमः। पान्थः ग्रामं गच्छन् तृणं स्पृशति इत्यत्र पश्यन्तु, तस्य तृणस्पर्शनकर्म ईप्सितं नास्ति, अनीप्सितमस्ति, तथापि तत्र द्वितीयाविभक्तेः उपयोगः कृतः। पान्थः ग्रामं गच्छन्, ग्रामगमनं तस्य ईप्सिततममस्ति, तथापि तृणं गच्छन् सः तृणं स्पृशति इति कारणात् द्वितीयाविभक्तेः उपयोगः कृतः। वैरिभिः गृहीतः देवदत्तः वृषं भुङ्क्ते, अत्रापि इच्छा नास्ति, तथापि तत्र द्वितीयाविभक्तेः रूपम् उपयुक्तमस्ति। तृतीयम् उदाहरणं पश्यत। कन्या पुष्पाणि चिन्वती कण्टकान् स्पृशति। कण्टकस्पर्शनक्रिया इष्टा नास्ति, तथापि अन्यस्मिन् कर्मणि निरता, पुष्पचयनकर्मणि निरता
सा कण्टकान् स्पृशति इत्यस्मिन् अर्थे एतादृशं वाक्यं प्रयुक्तम्। एवमेव द्विकर्मकधातूनां प्रयोगावसरे कर्मकारकत्वात् द्वितीया विभक्तिः भवति। उदाहरणं पश्यत, गोपालः गां पयः दोग्धि। अत्र दोग्धि इति द्विकर्मकधातोः रूपमस्ति, अतः गाम् अपि द्वितीयाविभक्तिरूपं, पयः अपि द्वितीयाविभक्तेः रूपमस्ति। वामनः बलिं वसुधां याचते। अत्रापि वसुधाम् इति द्वितीयाविभक्तेः रूपं प्रयुक्तम्। एवमेव बलिं तत्रापि द्वितीयाविभक्तेः रूपं प्रयुक्तं। पान्थः माणवकं पन्थानं पृच्छति। अत्रापि पृच्छति इति द्विकर्मकधातुविशिष्टं रूपमस्ति, अतः अत्रापि द्वितीयाविभक्तेः रूपम् उपयुक्तं। गुरुः बालं धर्मं ब्रूते इत्येकम् उदाहरणमपि अस्ति। कृषीबलः अजां ग्रामं नयति। अत्रापि कर्मद्वयं प्रयुक्तम्। एवं द्विकर्मकधातूनां स्मरणं भवन्तः कुर्वन्तु, तेषां विषये इतोप्यधिकं जानन्तु। एवमेव अन्यः कश्चन नियमः अस्ति अत्र द्वितीयाविभक्तिरूपाणाम् उपयोगे वाक्येषु। तं नियममपि किञ्चित् जानीमः। अकर्मकधातुभिः योगे देशकालक्रियापरिमाणवाचकस्य कर्मकारकत्वात् द्वितीया विभक्तिः भवेत्। अयञ्च कश्चन नियमः अत्र अस्ति। उदाहरणानि दृष्ट्वा जानीमः। छात्रः सप्ताहं वसति। अत्र वसधातुः अकर्मकधातुः अस्ति, तस्य योगे सप्ताहं वसति कालवाचकस्य सप्ताहशब्दस्य द्वितीयाविभक्तेः रूपम् अत्र दत्तं। सः तत्र गोदोहं तिष्ठति, तस्मिन् काले तिष्ठति इत्यस्मिन् अर्थे। अग्रे पश्यामः, कश्चन अन्यः नियमः अत्रापि अस्ति। गत्यर्थक अवगमनार्थक भक्षणार्थक शब्दकर्मकाणाम् अकर्मकाणां प्रयोज्यकर्ता प्रयोजककर्तुः क्रियां प्रति कर्मकारकत्वात् द्वितीया विभक्तिः भवेत्। अयञ्च नियमः स्मर्तव्यः। पिता बालं विद्यालयं गमयति। बालः विद्यालयं गच्छति, पिता बालं विद्यालयं गमयति इत्यस्मिन् अर्थे विद्यालयम् इति द्वितीयाविभक्तेः उपयोगः कृतः। गुरुः छात्रं श्लोकार्थं बोधयति। श्लोकार्थं बोधयति कर्मकारकत्वात् श्लोकार्थं द्वितीयाविभक्तौ प्रयुक्तं। माता शिशुम् ओदनं भोजयति। शिशुः भुङ्क्ते, माता भोजयति। अध्यापकः बालं गद्यं पाठयति। गद्यं पाठयति। तरुणः वृद्धम् उपवेशयति। अत्रापि वृद्धम् इति द्वितीयाविभक्तेः उपयोगः एतस्य नियमस्य अनुसारं कृतः अस्ति। अग्रे पश्यन्तु। जल्पति, विलपति, आभाषते, पश्यति इत्येतेषां प्रयोज्यकर्ता प्रयोजककर्तुः क्रियां प्रति कर्मकारकत्वात् द्वितीया विभक्तिः भवति। गुरुः विद्यार्थिनं किमपि जल्पयति। अत्रापि उदाहरणं दृष्ट्वा ज्ञात्वा नियमम् अनुसृत्य वयं विभक्तीनाम् उपयोगं कुर्मः। विशेषतः द्वितीयाविभक्तेः उपयोगम् अस्मिन् अवसरे कुर्मः। द्वितीयम् उदाहरणं। पिता पुत्रं शब्दार्थम् आभाषयति। पिता पुत्रं शब्दार्थम् आभाषयति। माता शिशुं शुकं दर्शयति। माता शिशुं शुकं दर्शयति। स्वामी भृत्येन भारं वाहयति। अग्रिमम्। अम्बा बालेन अन्नं खादयति। एतादृशसन्दर्भेषु वयं विशिष्टरूपेण
कारणात् द्वितीयाविभक्तेः उपयोगं कुर्मः। एवं संस्कृतसम्भाषणावसरे कुत्र कुत्र द्वितीयाविभक्तेः उपयोगः कर्तव्यः इति अवश्यं ज्ञातव्यं। यतः बहवः द्वितीयाविभक्तेः प्रयोगावसरे प्रथमाविभक्तेः प्रयोगं कृत्वा दोषं कुर्वन्ति। तदर्थम् अवधानेन एतादृशनियमानाम् अध्ययनं कृत्वा वाक्यप्रयोगः कर्तव्यः। पुनः पुनः एतादृशविचारान् जानन्तु, संस्कृतेन सम्भाषणं कुर्वन्तु। वदामि संस्कृतं, नमामि भारतं। धन्यवादः। पुनः तृतीयाविभक्तेः प्रयोगः कथं भवेत्, कुत्र भवेत् इति विचारं स्वीकृत्य आगमिष्यामि। तावत्पर्यन्तं शुभमस्तु।